तो तदहर्जातस्य शिशोः रुरुदिशोर् मूलाधाराद्यस्तु प्रणवमुदितो भव बालः उच्चैः रुदति। यदि कदाचित् भवता कस्य शिशोः रुदनं तत्र अवधानपूर्वकं यदि श्रूयते तत् मूलम् आरभ्य कण्ठपर्यन्तं तस्य वाक् प्राण और जठराग्निः यद्वा चिदग्निः येषां संयोगेन उपरि गत्वा कण्ठात् बहिर्निर्गच्छति। जी योगिभ्यस्तु बुद्धिपूर्वकम् अनुसन्धीयते, किन्तु तन्निसर्गतः एव स्वरसतोऽपि बालानां मूलाधारे भवति। जी अथ हृदयो बुद्धियुक्तो मध्यमाख्यः स एव वक्ते वैखरीति। सा एव पश्यन्ति वाक् शब्दार्थयोः ईषत् पार्थक्ये सति। तत्र पार्थक्यं कथं तत्र भवति शब्दार्थयोः परायां शब्दार्थयोः अविनाभावः वर्तते। पश्यन्त्यां किमपि ईषत् पार्थक्यं भवति। अर्थः शब्दम् अतिशेरते। तदनन्तरं मध्यमायां स्वबुद्धियुक्तो अर्थः सर्वेषां स्फुरति और वैखर्यां शब्दार्थयोः एकान्ततः पार्थक्यं भवति। तर्हि एव अग्नि उच्चारणेन अग्निमुखदाः न भवति। तत्र वादिना आशङ्क्यते यदि शब्दार्थयोः अविनाभावः औत्पत्तिकः सम्बन्धः तो अग्नि इति उच्चारणे नैव मुखदाः कथं न भवति। राम सलाही जी संप्राप्ता जी प्रमन्ति संपदा सब अस्माकं मते तादात्म्यं भेदसहिष्णुः अस्ति अभिन्नत्वेन प्रतिमानत्वमेव किंच बौद्धार्थेन सह तादात्म्यं बाह्यार्थेन सह नास्ति संपदा। ये मौदां ग्रन्थे एव लिखितं। जी पूर्वपक्षतया नागेकवचनेनैव क्वचित् प्रतिपादितं संपदा इहापि तद्भवति, किन्तु क्व भवति पश्यन्त्याम् और परायां भवति। परायां तु एकान्ततर्येव, नो चेत् ये मन्त्रादीनाम् आम्रेडनेन तेषां साफल्यं न भवितुमर्हति। यदि पश्यन्त्यां शब्दार्थयोः ऐकलौल्यं न स्यात् तर्हि मृत्योर्मुक्षीयमामृता इति जन्यपूकस्य अस्य जपं विधाय अस्य जापकस्य मृत्योः मोक्षः अमृतेन योजनं न भवितुमर्हति। यतो हि भवति एवं भवति वैदिकाः आनो भद्राः क्रतवो यन्तु विश्वतः यदि शब्दार्थो पश्यन्त्यां यदि पदवाक्ययोः पदार्थानुसन्धानपूर्वकं वेदघोषः क्रियते तर्हि नूनं भद्राक्रतवः परितः आयास्यन्ति, नो चेत् केवलं वाग्व्यापार एव। मूर्खस्थलपठित सुखस्थलपठितवत् वाग्व्यापारं मात्रम् एव तत् स्यात्। तदुक्तं तस्याधस्तात् त्रिकोणाभं जुत। अच्छा, तो मूलाधार कीदृशं मूलाधारं यतः तदहर्जातस्य शिशोरपि परावाचाः परावाको उदैति अग्रे वक्ष्यति। अथ सूक्ष्ममर्थं दर्शयति मूलं जगदमूलभूत इत्यादि। तत्र मूलाधार इत्यस्य नैर्कुतिको अर्थः स्वीक्रियते निटिलानन्दनाथेन, निटिलानंद स्वामी। निटिलानंद स्वामी प्रयोगक्रम दीपिकायाः कर्ता वर्तते। तो जगन्मूलभूता भवति मूलाधारः। चिदात्मनो जगन्मूलत्वं यदुक्तं शारदा एव तद्वारेण जगदुपादान निमित्तं चेति। शारदा भगवती वागात्मेदु सृष्टि वाङ्मयी शाब्दी सृष्टि यतो हि मूलाधारे परादिक्रमेण उदैति अतएव शारदा एव तद्वारेण जगदुपादान निमित्तं भवति। अत उक्तं परिणामिनीति मायाशक्तेति तत्र अध्यस्तम् अचिद्रूपं गृह्यते।
अध्यस्तम तस्याभिव्यक्तिः स्थानत्वात् तदुक्तम अस्य तस्य अधस्तात् त्रिकोणाभं ज्योति आधारम् इति तस्मादपि तदुभयमपि सह गृह्यते प्रथममुदितः यः प्रथममुदितोऽर्थः यश्च भावः स पराख्यः इति सम्बन्धनीयम्। भावशब्दस्य को अर्थः यश्च भावः पराख्यः। अत्र अस्मिन् पदे भावः इत्यनेन किमभिप्रेतं भावशब्दार्थमाह जगदभावयति इति भवन क्रियायाः कर्तृत्वम् अत्र भावशब्देन अभिप्रेतम्। किमिह उक्तं भवति इत्याह चैतन्याभास विशिष्टतया चैतन्याभासस्य भावस्य चैत्य एकतया प्रतिनिदेशाद अयमर्थो लभ्यते। चैतन्याभासयोगे फलं प्रकाशिका इत्युक्तम्। मूले अच्छा ये बालक भोविवर्ट जी जी स्वामी शरण। बहुधा मूलम उद्घाट्यते। तृतीय पटल ये मूलम और विवरणम पठ्यते। तेनत्र यदस्माभिः बहुकालपूर्वम् अस्य पाठः अस्य पारायणं कृतम् अत एव सहसा न स्फुरति। प्रयोगक्रम दीपिका अस्माभिः व्याख्यायते। मूलाधारात् प्रथममुदितो प्रथममुदितं यश्च भावः पराख्यम्। अत्र भावः इति पदेन किम् अभिप्रेतम्? भावः चैतन्याभासयोगे फलं प्रकाशिका इत्युक्तं। चैतन्याभास विशिष्टतया तथाविधस्य स्वरूपस्य प्रकाशिका इति भावः। नित्यसिद्धत्वात् निष्पन्दत्वं सस्पन्दत्वावस्था तस्य इति शेषः। स्पन्दः स्पन्दनं चलनं। स्पन्दः चलनं किंचित् चलनं वा? स्पन्दनं चलनं सामान्य स्पंद प्रकाश रूपिणीमिति सामान्य शब्दः स्पंद प्रकाश शब्दाभ्यां संबंधनीयः। अध्यात्मम् इत्यधिदैवतम् अभिव्यक्तिः सृष्टि प्रवृत्ति नित्यैव अध्यात्मं तु विवक्षायाम् एव अभिव्यक्तिभेदः सूचितम् यदुक्तं निर्धारितम् अर्थम् एषा अर्थम् एषा इत्यादि। मूलाधारादिति परायासु मूलाधारे एव स्थानं तत्र नित्योदिततया अभिव्यक्तेरित्य अवबोध्यम् अवबोद्धव्यम्। नित्योदितत्वं स्वरसतोऽपि नित्यम् उदितं नित्यम् उदैति। सामान्य ज्ञान रूपत्वात् पश्यन्ति इति अन्वर्थः विधानं दर्शनं यः स्वार्थस्य अपरोक्षतया अवभासनम्। वाघैव पश्यन्ति वदति। ताण्ड्यमहाब्राह्मणे एवं लिखितं वाघैव पश्यन्ति वदति। स्वार्थस्य अपरोक्षतया अवभासनम् अत्र दर्शनं बाह्यान्तःकरणादि आत्मिका यदुक्तम् इन्द्रियान्तं मध्यमा तदर्थात्मकम् इति विशेष स्पंद संकल्पादि सतत्वात्। ये स्पदि धातुः किंचित् चलनार्थे भवति। चलनार्थे वा द्विवेदी महाभाग? जी संपदा। ये स्पदि धातुः स्पदि आप प्रवणे स्कुंदनम इति चलनम हाँ किंचित किंचित चलने किंचित चलनं किंचित् चलने तदर्थैव अत्र विवरण अत्र प्रयोगक्रम दीपिकाकारेण तत्तदर्थ स्पंदनं चलनं विवलितम् किन्तु विशेष स्पंद संकल्पत् तदर्थ विशेषतया अवभासनात् विशेष स्पंदः इति लिखितम्। जी गमनं न स्पन्दः इति क्वचित् वाक्येन तत् प्रामाण्यमस्ति न वा? तत्र भवति प्रसिद्ध प्रयोग दर्शनम् अपि प्रमाणी। ये मंदः स्यन्दनं हाँ जी संपदा। धातुषु स्यदि किंचित् चलने इति धातुः वर्तते। जी
संकल्पादिशब्देन संकल्प विकल्प निश्चय विमर्शनात्मने विमर्शनात्मना किति एतदुक्तम्। सत्तत्वमपि सत्तत्वमेव प्रेरकवर्गः सर्वोऽपीति द्विविधः कालो मनोबुद्ध्यवस्थान प्रयत्नाद् इति एतत् सर्वम् उक्तम्। अथवा एतत् चतुष्पदी अपेक्षया विकल्पः। गायत्र्यस्य एकपदी द्विपदी त्रिपदी चतुष्पदी चतुष्पदी अपेक्षया विकल्पः। किञ्चित् योनि न मिलति। जी निरसनं सुषुम्नाबद्धः पवन प्रेरित इति च उभयं पश्यन्ता दिश्वपि समानम्। श्लोकमपि पठ्यतां द्वितीयपटलस्य चतुश्चत्वारिंशत्तमः श्लोकः। चतुश्चत्वारिंशत्तमः श्लोकः वर्तते। स्रोतो मार्गस्य विभक्तत्वहेतु तत्रारणानां जायते न प्रकाशः तावद् यावत् कंठमूर्धादिभेदो वर्णव्यक्तिः स्थानसंस्था यतोतः। श्रवणम्। जी स्रोतो मार्गस्य अविभक्तत्वहेतोः। स्रोतो मार्गः वाचां यः श्रोतः परामारभ्य पश्यन्ति मध्यमा वैखरीपर्यन्तं यः श्रोत तस्य मार्गः तस्य यतो हि तत् अविभक्तं भवति तदहर्जातशिशोः अविभक्तं भवति तत्रारणानां जायते न प्रकाशः। अकचटादि वर्णानां तत्र प्रकाशः न जायते। तो कदानीं पर्यन्तं प्रकाशः न जायते तावत् यावत् कंठमूर्धादिभेदो वर्णव्यक्तिः तान संस्था यतोतः। वर्णानाम् अभिव्यक्तिस्थानानां कंठकालो ओष्ठदन्त और किं भवति मूर्धा जिह्वा इत्यादीनां यावत् सम्यक्तया अभिव्यक्तिर्न भवति तावत् वर्णानां वर्णव्यक्तिः न जायते। विवरणकारः लिखति जातेन शिशुना रोदनव्याजेन एवं किमुच्यते किमप्युच्यते चेत् कथं वर्णान् अभिव्यक्तिरिति प्राह स्रोतः। तो वर्ण रोदनव्याजेन एवं किमप्युच्यते। रोदनव्याजेन ये तत्र कारिका भी वर्तते। बम बम वेति यथा बाला शिक्षमाणा प्रभाषते अव्यक्तं तद्विदां लोके व्यक्ते भवति निश्चयः निर्णयः वा। ये पाठः निश्चयः वर्तते अव्यक्तं तद्विदां लोके व्यक्ते भवति निश्चयः। यावत् कंठमूर्धादिभेदो वर्णव्यक्तिः स्थानसंस्था यतो तावत् तावत् अस्पष्ट अभिव्यक्ति कंठताल्वादि अपेक्षां विनापि यत् उच्यते तत् शिक्षमाणः पित्रादिभिः मातृभिः तावत् केवलं बालकः किं विवक्षति तावत् विवक्षा मात्रं भवति। तत्र किमपि अभिव्यक्तेः स्फुटतया अभिव्यक्तिर्न भवति विवक्षा मात्रं तावत् भवति। तो संकल्पात् प्रेरकवर्गः सर्वोऽपीति ज्ञातास्मीति यदा भावो मनोहंकार बुद्धिमान् जातश्चित् पूर्वको जंतो स्वभावक्रमवर्धितः गर्भे विवेकवतो अपि यस्य माया प्रभाववशात् अविवेकपूर्वकं संसारक्रमं माह ज्ञातास्मीति यदा अस्य भावो भवति तदा अहंकारादौ आत्मबुद्धिः दृढ़तरा जाता इत्यर्थः। अहं भावबद्धस्य मम भाव प्रकारमाह चित्पूर्वकम् इत्यादिना। तो अहं भावबद्धस्य अपि शिशोः अहंकार इति अहमहम् इति तत्र बाल्यादिष्वपि जागृतादिषु तथा सर्वासु अवस्थास्वपि व्यावृत्ता स्वनुवर्तमानमहमित्यन्तःस्फुरन्तस्तदयन्तः अहमहमिति स्फुरणा तदहर्जातबालकस्यपि भवति। गर्भस्थशिशोरपि गर्भस्थशिशोः पुराणादिषु तु सप्तमे मासे गर्भाधानात् सप्तमे मासे तत्र यदानीं सीमन्तोन्नयनं क्रियते तदनन्तरं भवति अहन्तायाः स्फुरणा। किन्तु जीवदृष्ट्या तु सदैव भवति। तो अत्र अहंकारः त्रिप्रकारः मनोबुद्ध्यादि
स्थानप्रयत्नादि इति एतत् सर्वमुक्तं सुषुम्नाबद्ध प्रवणप्रेरिता इति चोभयं पश्यन्त्यादिषु अपि समानम्। अथवा अर्थान्तरो हे एक चतुष्पद्यपेक्षया विकल्पः सूक्ष्मापरा प्रथमोदित इति सूक्ष्मभावः इति च परा इत्यवबोध्यं सप्तपद्यपि वाक् ये सप्तहस्तासो मन्ये अस्यैव कश्चित् आगमिकं व्याख्यानम् अत्र वर्तते। मूलशब्देन संविद आधारशब्देन च तत्पूर्वदशायाः शून्यस्य ग्रहणम् इत्यवबोद्धव्यम्। परादीनाम् आकारः तावत् अविहितः शून्यादीनां तु दर्शयति तत्र अनुत्पन्न अर्थान्तरोः अथवा एकचतुष्पदी अपेक्षया विकल्पः। जातश्चित् पूर्वको जन्तो स्वभावः क्रमवर्धितः गर्भो विवेकवतो अपि अस्य माया प्रभावात् अविवेकपूर्वकं संसारक्रमं माह ज्ञातास्मीति यदा अस्य भावो भवति तदा अहंकारादो आत्मबुद्धिः दृढतरा जाता इत्यर्थः। अहं भावपत्तस्य मम भावप्रकारम् आह चित्पूर्वकम् इत्यादि। चित् शब्देन उक्ता मन आदयः कथ्यन्ते अहंकारपूर्वको भावः। तो प्रेरक द्विविधः कालो मनोबुद्ध्यादि स्थान प्रयत्नादि इत्येतत् सर्वमुक्तम्। द्विविधः कालः सुषुम्नाबद्धः पवनप्रेरित इति चोभयं पश्यन्त्यादिषु अपि समानम्। अथवा एकचतुष्पदी अपेक्षया विकल्पः सूक्ष्म परा इति प्रथममुदित इति सूक्ष्मभावः च परा इत्यवबोधव्यं सप्तपद्यविभाग इति मूलशब्देन संवित् आधारशब्देन च तत्पूर्वदशायां शून्यस्य ग्रहणम् इत्यवबोधव्यं। परादीनाम् आकारस्तावत् अविहितम् शून्यादीनाम् आकारः दर्शयति तत्र अनुत्पन्ना सा तत्त्वसंज्ञा इति उक्तरूप अनुत्पन्ना भवति। निष्पन्देन इति अनेन संविदादि उत्तरावस्थानां सस्पन्दत्वम् अपि सूचितम्। उत्पन्नावस्था परा इति दर्शयति मूलाधारात् प्रथमोदिता यश्च भावः पराख्यः पूर्वोक्त एव इयम् एतावद् उपपादनम्। इह पंचपद्यभ्युपगमे सप्तपद्यभ्युपगमे वा अकजटकपद यशाद्ययी इत्यत्र व्यापकत्वेन अस्याः न्यास इति परान्यासात् पूर्वमेव आसां न्यासोऽपि स्वमन्त्रैः कर्तव्य इति ज्ञेयम्। तत्र ये परादिन्यासः अस्य श्रीविद्यार्णवे और अस्मिन्नपि ये अस्माकं क्रमे यद् अस्मिन् तु सम्पूर्णं श्रीविद्यारत्नाकरे तु नास्ति सम्पूर्णं किन्तु परादिन्यासः तत्र निर्वाणन्यासः परादिन्यासः मूर्धि स्थाने आज्ञाचक्रे हृदये विपरीतक्रमेण भवति। परायां द्वादशान्ते परावाग् इत्यादीनां परादि पुष्पाञ्जलौ अपि समानमेतत्। रोदनव्याजेन पठ्यताम्। रोदनव्याजेन इति स्वावस्थाद्योत्वं शब्दरूपम् एतदिति स्थितौ रोदनध्वनिरूपाधिमात्रम् एव स्यादिति भावः किम अप्युच्यत इति शब्दरूपमिति भावः किमपीति स्वतः एवानिर्वचनीयाकारं वर्णपदाद्यनभिज्ञत्वाद् उत्पन्ना मात्रस्येत्य अभिप्रायः। कथं वर्णानाम् अभिव्यक्तिरिति तस्य निर्वचनीयत्वेऽपि केनचिद् वर्णमात्राकारेण अवश्यं भाव्यं तस्य कथनम् अभिव्यक्ति इत्यर्थः। यद्वा किमपीति वर्णानां सद्भावे अप्यस्माभिर्विज्ञानीयम् इति भावः कथं वर्णानाम् अभिव्यक्तिरिति तत्र विद्यमानानाम् अपि वर्णानां कथनम् अभिव्यक्ति इत्यर्थः। ननु कथं वर्णानां सद्भावो रोदनध्वना अवसीयत इति उच्यते। वाक्यात्मकस्यैव शब्द वर्णपदादि अनभिज्ञत्वात् उत्पन्नमात्रस्य इत्यभिप्रायः। अनिर्वचनीयकारं तत्र वर्णाः तत्र व्यापकत्वात् अकचटादिवर्गाणां तत्र शिशोः पश्यन्त्यादि अवस्थायां परायां वा न भवन्ति इति न वक्तव्यं किन्तु
तत्र व्यक्ति न भवति। कथं वर्ण अनभिव्यक्तिरिति तत्र विद्यमानानपि वर्णानां कथं अभिव्यक्तिरित्यर्थः। ननु कथं वर्णानां सद्भावो रोदनध्वनावसीयत। रोदने तु तत्र स्पष्टतया किमपि वर्ण अकचटादि वर्णानाम् अभिव्यक्तिः न भवति। तो तत् वर्णाः यद्वा तत्त्वानि तत्र निहितानि सन्ति इति कथं ज्ञातुं शक्यते। उच्यते वाक्यात्मकस्यैव शब्दरूपस्य स्वावस्था अभिव्यञ्जकता उपपत्तेः। रुदनादि शब्दानां रुदनादिषु वर्णपद तदर्थ संबंधादि अनभिज्ञत्वेपि स्वैच्छिकवर्णमात्र संभवात् वर्णानां सद्भावः रोदनध्वनौ अपि अवसीयत। श्रूयते हि बृहस्पति प्रथमं वाचो अग्रम यत् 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 प्रैरतना यत् प्रैरतनामधेयं ददाना। वाचम अग्रम यत् प्रैरतनामधेयं ददाना। प्रैरतनाम वाक् बृहस्पतेः प्रथमं समुत्पन्न। स्रोतो मार्गस्य किं पठ्यताम्। स्रोतो मार्गस्येति वचः स्रोतो वर्णपदाद्याकारेण प्रवाहः तस्य मार्गः तत्स्थानलक्षण एव तदाह अक्षरभिव्यक्तिस्थानस्येति तत्र तावद् वर्णानां प्रकाशो न जायत इति मूले अन्वयः यावत् कण्ठमूर्धादिभेद इति भेदो विवक्तत्व कृष्ण स्वस्वाकार संपत्तिः कण्ठमूर्धादि अवयवानां सम्यग् भेदे निष्पन्न एव तदन्तर्गत स्रोतो मार्गोऽपि विभक्ता स्याद् इति भावः। कुत एवम् इत्यत्र यतो वर्ण व्यक्तिस्थान संस्था अत इति यस्माद् वर्णानाम् अभिव्यक्ति कण्ठमूर्धादि स्थान संस्था तस्मादित्यर्थः। एवं तावज्जातमात्रेऽपि वाचः कृष्णा प्रवृत्तिरुक्ता। अग्रे पठामि समझने। ये चतुश्चत्वारिंशत्तमः श्लोकः व्याख्यातः। जी। इदानीं ज्ञातास्मीति यतो भावो शिशोः संसारबन्धनक्रमः। तो जात एव शिशुः तत्र एकः अहमर्थः परावाक् अहमर्थाकारा भवति। परावाची पश्यन्त्यां शिम्बीरसन्यायेन शिम्बीकोशन्यायेन शब्दार्थयोः विन्यासः भवति। पश्यन्त्यां भवति मयूराण्डरसन्यायेन और परायाम् अहमर्थः और तत्र अहमर्थरूपेणैव परायाः परावाक् तत्र वर्तते। तत्र परा तावत् जातमात्रेऽपि वाचः कृत्स्ना प्रवृत्तिरुक्ता तदेतद् वैखरी मात्रमेव। किन्तु अत्र केषाञ्चित् मते यावत् जीवेन आत्मना न प्रविश्यति तावत् मूलाधार अव्यक्तिर्न भवति। किन्तु अन्यत्र मतान्तरे तु भवति। ओम् इत्यन्तर्नदति नियतं या प्रतिप्राणिशब्दो किं वर्तते। ओम् इत्यन्तर्नदति नियतं यः प्रतिप्राणिशब्दः वाणी यस्मात् प्रसरति परा शब्दतः शब्दतनमात्रः प्राणापानात् वहति च समाौ प्राप्यते ब्रह्मनाडी। प्राणापानो वहति च समौ योमिधो ग्राससक्तो देहस्थं तं परम श्वेता भूत्वा देहस्थं तं सपदि परमादित्यमाद्यं प्रपद्ये। अच्छा भवतु नाम तो तत्र स्वरसतोऽपि ये अग्रे किं वर्तते स्रोतः स्वरसतोऽपि केनापि अप्रेरितेन वाचां कृष्णा प्रवृत्तिः भवति। किन्तु शनैः शनैः यदानीं
डिम्भः तस्य मायावातेन आच्छन्नः भवति तदानीं तस्य प्राक्तनं ज्ञानं विवेकः वा परावाची परावाक् तस्य शनैः शनैः आच्छाद्यते विस्मार्यते व्यामोहकत्वेन मायया तत्सर्वं माया भाववशात् तत्सर्वं किं भवति विस्मार्यते व्यापार विशेष विधित्सुः आचार्यो जातमात्रस्य तत्पर्यन्तम् अवस्थामाह ज्ञातास्मीति ज्ञातास्मीति यदा भावो मनोहंकार बुद्धिमान जातश्चित पूर्वको जंतोः स्वभावः क्रमवर्धितः बध्नाति माता पित्रोस्तु यथा बंधुचक्रमात् सपीत्वा बहुधा बहुशः स्तन्यं मातरं स्तन्यदायिनीम् इच्छन् रोदीति तां वीक्ष्य तत्र स्यादितरेतरं बन्धस्तदाधिककर्तारम् अतिस्निग्धम् अनन्यगम् अग्रे पठ्यताम् जातस्य तावत् इदानीमेव वा स्वल्पकालेनापि वा ज्ञातास्मीति इति अहमित्येवं रूपो माया निमित्तिको भावः उत्पन्नः स्यात् तत्रापि प्रायं दर्शयति गर्भ इति विवेकवत् इति यदुक्तं पुरा कृतानां पापानां इदं संस्मरश्रीति मोक्षमेव किल इच्छया इति च मायाभाववशात् इति मायानिमित्तको भावोऽन्तः करणवृत्तिविशेषो मायाभावः मूले ज्ञाता स्म इत्यादि न अहं भावबन्धो अभिधीयते जातस्य तावत् तदानीम् एव वा स्वल्पकालेन अपि वा ज्ञातास्म्य मित्येवं रूपो मायानिमित्तको भावोत्पन्नः स्यात् स यदा तस्योत्पन्नस्तदा स जन्तुरहङ्कार बुद्धिमान् जातो भवेदिति अहङ्कारेण बुद्ध्या चातिशयेन युक्तः यद्वा अहङ्कारे अहं बुद्धिरहङ्कार बुद्धिः तद्युक्त इति अत्र अत्र अहङ्कार ग्रहणं प्राणेन्द्रियदेहोपलक्षणम् एतदाह तदा अहङ्काराद् अवात्म बुद्धिर्दृढतरा जातेति तत्र ज्ञातास्मित्यहङ्कारे बुद्धौ च आत्म प्रत्ययः प्राणिम् इति प्राणे द्रष्टास्मि श्रोतास्मीति इन्द्रियेषु स्थूलो अस्मि कृशो अस्मीति देहे संपन्नोऽस्मि विपन्नोऽस्मि इति बाह्यार्थेष्विति मूले चित्पूर्वक इति बन्धुषु चक्रमादित्यन्तं वाक्यं तदभिप्रायम् आह अहङ्कारबद्धस्येति अहङ्कारपूर्वक इत्यहङ्कारदिष्व अहं प्रत्ययपूर्वको भाव इत्यर्थः मूले क्रमवर्धित इति बालक्रमेण कालक्रमेण कालक्रमेण परिचयक्रमेण च वृद्धिं प्राप्तः सन्नित्यर्थः पूर्वं माता पित्रोस्तु बध्नाति ततः क्रमात् बन्धुषु च बध्नात् इत्यन्वयः ये बन्धः बदनाति इति पदेन किमभिप्रेतं बन्धः शक्तिः ममायम् इत्येवं दृढतरप्रत्यक्षः सर्वादो माता तदनन्तरं पिता तदनन्तरं बान्धवेषु तत्र अहमिदं ममेदम् एषु सत्सु अहं न भवामि एषु सत्सु अहं भवामि एषु असत्सु अहं न भवामि इत्याकारकः बन्धः भवति इत्याकारकः बन्धः भवति शक्तिः आसक्तिः वा जी पौष्कल्यापत्तिरुच्यते मम भावबन्धस्य पौष्कल्यापत्तिरुच्यते पन्यम् इति अन्यम् इति फलभवन्ति इति तन्भवं क्षीरं तामातरं स्तन्यदायिनीं वीक्ष्य स्तन्यमिच्छन् रोदिति इत्यन्वयः अनेन तत्र स्याद् इति सेदुरेदब्बम् इत्यत्र निबन्धनम् अप्युक्तं कर्तार अमिति तत्राप्यत्यन्तं वाक्यं तत्रानुषडङ्गम् आह तत्रापि ममत्वबन्ध अनुसङ्गम् आह बन्धः पिता पुत्रयोरितरेतर ममत्वबन्ध इति भावः प्रमोदत् इति ममत्वप्रत्ययकृत्या प्रीतिर्दर्शिता इति तो शनैः शनैः शिशोः संसारक्रमबन्धः पुरा एकः शिशुः एव आसीत् कः मे कः पिता कः माता कः
तो तत्सर्वं तस्मै न स्फुरति डिम्भाय अर्वकाय। तो तदानीं यदानीं स रुदति तदानीं तस्य मूलम् आरभ्य मूलाधारम् आरभ्य परादिक्रमेण वाचां प्रसरः भवति। तदनन्तरं मध्यमायां माता पिता मातुलः जातिबान्धवाः एतान् येषां मम भावबन्धनः भवति। पश्चात् जायते बालकानां मम माता मम पिता अमुकस्य माता अन्यस्य पिता इति ममकारः आदौ अहंता उदेति तदनन्तरं ममता उदेति। ममतायाः उदितायां पिता पुत्रयोरितरेतरममत्वबन्धः इति भावः। तत्र तेन माता प्रीणाति माता पिता च प्रसीदति बालकश्चेषु प्रसन्नेषु प्रसीदति। तो एवं अनयोः अन्योन्य इतरेतर ममत्वबन्धः भवति। एवं भवति माया संसार माया बन्धनम्। एवं संबंध संसार बांधवो विस्मरिष्यति पूर्वकर्म च गर्भस्थम उद्धूति क्लेशमेव च। उद्धूति उद्भूति ही क्लेशमेव च। तो मातृ पितृ इत्यादि स्नेह निबद्धः जन्तुः जातकः तस्य पूर्वं यथा विवेक बुद्धि येषु असत्सु यादृशी विवेक बुद्धि आसीत् सा विवेक बुद्धिः आच्छाद्यते। यद्यपि आच्छादन पूर्वको विक्षेप स्यात् किन्तु विक्षेप कार्यं यत् संसार फलं नानाविध प्रमोद रूपं तदा स्वाद क्रमेण आच्छादन प्रजय क्रमो भवति इति विक्षेप पूर्वकम् आच्छादनम् उक्तम्। तत्र ममकारः इत्यादि पूर्वकं प्राग उत्पन्नस्य विवेक बुद्धिः आच्छादनं भवति। मूल एवं संबंध संसार बांधव इत्येवं विग्रह। 49तमः सम्पूर्णं पठ्यते। शुक्लसंहिता एवं संबद्ध संसारा बांधवो विस्मरिष्यति पूर्वकर्म च गर्भस्थम उद्भूति क्लेशमेव च। विक्षेप शक्ति विलसितमिति असति सत्व प्रत्ययकरी विक्षेप शक्ति तस्या विलसितमित्यम् उक्ता प्रमोदन पर्यन्ता स्वच्छंदतो वृद्धि आच्छादन शक्ते अभिः तद इति सत्य सत्वकरी पुनराच्छादन शक्ति तद इति विलसितं गर्भदशाया विस्मरणात्यंता संभावनायाम् अपि तद्विस्मरण पर्यन्ता स्वच्छंदतो वृत्तिः यद्यप्याच्छादन पूर्वको विक्षेप स्यात् किन्तु विक्षेप कार्यं यत् संसार फलं नानाविध प्रमोद रूपं तदा स्वाद क्रमेण छादन प्रचय कर्मो भवतीति विक्षेप पूर्वकम् आच्छादनम् उक्तम्। मूल एवं संबद्ध संसार बांधव इत्यस्येवं विग्रह संसारस्येव न तु मोक्षाय बांधवा एतैव मातृपितृ प्रभृति यस्य त एवं संबद्धा येनेति विस्मरणे हेतुः अयम् उक्तः यत्रैव बन्धस्तत्रैव मनसा प्रमोद लक्षणाभिरीति इति विस्मरणोपपत्तिः विस्मरिष्य इत्याच्छादन शक्तिर्व्यापार उक्ता संभावनया त्वेतत् सूचितं यद्यपि जात मात्रस्य बुद्धिरेव स्तुतया अभिविस्मरण संभवः किन्तु स्वानुभूत गर्भवास क्लेशस्य तीव्रतरतया पूर्वस्मरत्वेन बुद्धौ चिरकालानुवृत्ति संभवात्। ये इदानीमपि ये गर्भवासादि दुःखं यत् भवति ये कदाचित् तत्र जन्तुः प्रवृद्धस्यापि युवकस्य किशोराणां कदाचित् गर्भवाससदृशं दुःस्वप्नं भवति। तो तत्र विस्मरणोपपत्तिः तत्र तस्य दुःखस्य तस्य क्लेशस्य अतीव औत्कट्यात् इदानीमपि तस्य विस्मरणं कदाचित् सम्यक्तया न भवति। विस्मरिष्यति इति आच्छादन शक्तिर्व्यापार उक्तः। विस्मरिष्यति अग्रे विस्मरिष्यति संभावनया यथा हि माया शक्ति विस्मारकत्वं विस्मारक हेतूनां
पुत्रकलत्रादि ममत्वं यदानीं भूय एव वर्धते तदानीं गर्भवासादि दुःखं किं भवति जन्ममृत्युजरा व्याधि दुःखदोषादि दर्शनं तत् केवलं पुस्तकात् एव पठ्यते तत्र तस्मिन् दुःखबुद्धिः आच्छाद्यते अविवेकेन ममत्वातिरेकेन तस्य दुःखित्वबुद्धिः संसार जन्मादि दुःखं विस्मार्यते कारणेन तस्य विस्मरणं न भवति कथं न भवति यतोहि कथं न भवति विस्मरिष्यति इति आच्छादनशक्तिर्व्यापारः संभावनया तु एतत् सूचितं यद्यपि जातमात्रस्य बुद्धेरेव वस्तुतया अभिविस्मरणसम्भवः किन्तु स्वानुभूतगर्भवासक्लेशस्य जीवतरतया तीव्रतरतया दुर्विस्मरत्वेन बुद्धौ चिरकालानुवृत्ति संभवात् संसारनैरन्तर्ययोगिनः अपरिग्रहवतिनः ते आवेक्षा गर्भवासादि दुःखजा गतया निर्णाम एवं मनुना लिखितम् आगर्भवासादि दुःखजा गतयः आवेक्ष्य मनसि निर्वेदहम् आपद्यते निर्वेदः क्रियते निर्वेदः भवति वैराग्यं भवति तत्र संसारनैरन्तर्या अभिरतिवशादेव तद्विस्मरणेनैव भाव्यं तो पूर्वकर्म चेति पुराकृतानां पापानाम् इत्येतदुक्तम् अयमिह मूलाभिप्रायः गर्भगतस्यैव तावत् परवैराग्यं मुमुक्षातिशय उत्पन्नत्वात् परदेवात्मतत्त्वा अधिगमाधिकारो जातः किन्तु स एव उत्पन्नस्य माया भाव महिम्ना तिरोहितः स पुनर्बोधेन उद्बोध्य वर्धनीय इति तो यहापि तर्ह्येव देखिए आगमशास्त्रे किं वर्तते आगमशास्त्रे अनादि प्रबुद्धः भवति रुद्रः भवति अनादिप्रबुद्धः तत्र पूर्वमेव बहुधा अधीतं पूर्वमेव बहुधा ज्ञातं तत्र तस्य केवलं स्मारकत्वमेव भवति अनादिप्रबुद्धः अनादिप्रबुद्धधामः रुद्रः नूतनं किमपि न साध्यते यहापि परवैराग्य मुमुक्षा इत्यादीनि सहजतया एव यत् प्राप्यन्ते तेषामेव भवति पुनरुद्बोधनं नूतनं किमपि नैवाधीयते पश्चात् शिवः क्षमापय्यते आदौ कर्म प्रसंगात् कलयति कलुषं मातृकुक्षौ स्थितं मां विण्मूत्रा मेध्य मध्ये व्यथयति निठरां जातरो जातवेदः किं वर्तते स्मर्यते अपराधक्षमापणं जी स्वामी चरण आदौ कर्म प्रसंगात् कलयति कलुषं मातृकुक्षौ स्थितं मां विन्मुत्रामेद्य मध्ये क्वथयति नितरां जाठरो जातवेदा यद्यद्वै तत्र दुःखं व्यथयति नितरां शक्यते केन वक्तुं क्षन्तव्यो मे पराधः शिव शिव शिवभो श्रीमहादेव गर्भगतस्यैव तत्र परवैराग्यं भवति इदानीम् अपराधक्षमापणस्तोत्रम् अधीत्य यद् भवति तत्तु केवलं क्षमापणमेव किन्तु स एव उत्पन्नस्य मायाभावमहिम्ना तिरोहितः स उद्बोध्य वर्धनीय एव इदानीं वर्णपदादि अभिज्ञावस्थायां विवक्षमाणस्य कृत्स्नावैखरी स्यादिति तत् प्रसरप्रकारं प्रथमतः सम्भविनं दर्शयितुम् अथ स्वम् इत्यारम्भः इति आरम्भः पञ्चाशत्तमः श्लोकः वर्तते अथ स्वम् उत्तारयितुम् आवाहये जननीं मुहुः अवैषद्यान्मुखस्रोतो मार्गस्या विशदाक्षरम् स्वम् उत्तारयितुं जननीं मुहुर्मुहुः आवाह्वति आह्वयेत् तो तत्र अस्पष्टत्वात् किमपि वक्तुं सामर्थ्याभावात् अम्ब इति वक्तव्ये बं बम् इति वदति तर्हि एव भर्तृहरिणेन लिखितम्
बम बम बेति यथा बाला शिक्षमाणा प्रभासते अव्यक्तं तद्विदां लोके व्यक्ते भवति निश्चयः। मातुः किन्तु ज्ञायते। डिम्भः अरवकः किं विवक्षति इति मातृणा ज्ञायते, किन्तु स्वयम् अक्षराणाम् अविशदाक्षरम् आह्वयेत इति योजनी। उत्तारणम् उद्धारणम् कृच्छ्रस्वयादिषु निपतिताः बालकाः उच्चैः रुदति और क्वचित् वैखरी अवस्थायां किमपि विवक्षत्यपि बम बम इति उक्त्वा, किन्तु मातुः एव तद् ज्ञातुं शक्यते आरवकेन किम् उक्तं। तो यावत् तस्य वैखर्यां कास्नेन विकासः न भवति वर्णोच्चारणादीनां यथा स्थान वर्णानाम् उच्चारणं यथा कर्तुं सामर्थ्यं न जन्यते तावत् भवति, तावदेव वैकल्यं भवति। अस्य विवरणम् और प्रयुक्तं दीपिका श्वः अध्येष्यामः। अद्य किञ्चित् ये अवलोक्यते। तद्भेदव्यपदेशाच्च मान्त्रवर्णिकमेव च गीयते। त्रिपाठी जी क्रियते तत्र यस्य अत्र PDF इत्यस्य एनम् अपलोड् क्रियते। शिवमणिजी सन्ति किम्? प्रणम्यन्ते स्वामिनः। जी ये अत्र न दृश्यते। शिवार्कमणिदीपिका अपलोड् क्रियते। इदानीम् ये मान्त्रवर्णिकमेव च गीयते। अस्य ये ननु नियन्तुः परमेश्वरात् अन्यदस्तु जगत् कारणं ब्रह्म इति मतान्तरम् आशङ्क्य तथा सति स्वातन्त्र्यरहितस्य ब्रह्मणः केवलम् उपादानत्वसम्भवेऽपि प्राग्व्यवस्थापित जगदुभयकारणत्वं न घटत इत्याह परमेश्वरात् इति। इतः अग्रे पठ्यताम्। मान्त्रवर्णिकमेव च गीयते। जी स्वामिचरण। मात्रवर्णिकमेव च गीयते। प्रथमं भाष्यं आदौ भाष्यं पठामि वा स्वामिचरण? भाष्यं मान्त्रवर्णिकमेव च इत्यस्य भाष्यं पठ्यताम्। मान्त्रवर्णिकमेव च गीयते। यत् सत्यं ज्ञानमनन्तं ब्रह्म इति मन्त्रवर्णोदितं ब्रह्म तदेव अन्योन्यतर आत्मा आनन्दमयः इति आनन्दप्रचुरतया अन्यो अंतरात्मा। जी जी अन्यो अंतर आत्मा आनंदमयः। जी इति प्रचुरतया आनन्दमय इति गीयते। ब्रह्मपुच्छं प्रतिष्ठा इति ब्रह्मशब्दः प्रणववाचकः तस्य परमेश्वरवाचकत्वाद् आधारत्वम्। अत्र केचिदाहुः परमाकाशरूपः प्रकृत्यात्मा आनन्दमय इति श्रूयते, न विश्वाधिकं निमित्तं परं ब्रह्म यत् सत्यं ज्ञानमनन्तं ब्रह्म इत्युच्यते। तस्माद्वा एतस्मादात्मन आकाशसम्भूतः इत्याकाशादिप्रपञ्चप्रकृतित्वेन श्रुत आनन्दमयः परमाकाशः। परमाकाशरूपत्वम् अस्य यदेष आकाश आनन्दो न स्यात् इत्यतो अवगम्यते। ब्रह्मपुच्छं प्रतिष्ठा इति ब्रह्म आनन्दाकाशस्य आधारत्वेन अवगम्यते। अतएव स एको ब्रह्मण आनन्दः इति ब्रह्माश्रितत्वेन अवगम्यते। पुनः एष एव आनन्दो ब्रह्मेति व्यजानात् आनन्दाध्येव खल्विमानि भूतानि जायन्त इत्यादिना सकलभूतप्रकृतित्वेन अभिधीयते। तत्र आनन्दो ब्रह्म इति आनन्दस्य ब्रह्मत्वव्यपदेशस्तु ब्रह्मधर्मत्वेन तद अभेदात् सैषा भार्गवी वारुणी विद्या परमव्योमनुप्रतिष्ठा इति ब्रह्मधर्मस्वरूपे परमानन्दरूपे प्रपञ्चकृतौ परमशक्ति भार्गवी वारुणी विद्या कुतः स्वादागता भृगुरः वै वारुणी
जी योगुरः वै वारुणी पितरम उपससार अधीहि भगवो ब्रह्मेति। जी अन्तिमे अस्य तत्र उपक्रमः अत्र उपसंहारः। सैषा भार्गवी विद्या भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता ये अपरः मंत्रः। यदि ब्रह्मधर्मस्वरूपे जी इति ब्रह्मधर्मस्वरूपे परमानन्दरूपे प्रपञ्चकृतौ परमशक्तिपर्याये चिदात्मनि परमे व्योम्नि वारुणी विद्या समाप्ति इति समाप्ता इति उच्यते। समाप्ता इति उच्यते। ततो ब्रह्मधर्मस्वभावः प्रकृत्यात्मा परमाकाशरूपा परमशक्तिः आनन्दमय इत्युच्यते। तद्धर्मित्वेन प्रतिष्ठा इति उच्यते परं ब्रह्म। विज्ञानमयस्य तदुपासको जीवः प्रतिष्ठाभूतात् धर्मिणः ब्रह्मणः धर्मभूतस्य आनन्दमयस्य शक्त्यात्मनः भेदाद् आदर्शः भेद अदर्शनात् आनन्दमय आत्मा ब्रह्म इत्यभिप्रायेण आनन्दमयोऽभ्यासाद् इति सूत्रकारेण सूत्रितम् इति। एतावत्पर्यन्तमेव आसीत् एवं प्रति नैव अग्रेपि अस्ति सान्द्रः। अन्ये पुनः अस्मान् लोकात् प्रीत्य एतम् अन्नमयम् आत्मानम् उपसंक्रम्ये इत्यादौ अन्नमयादीनां प्रत्येकं चेतनवाचकात्मश्रुतिसम्बन्धात् संसारलोकाद् लोकाद् उकान्तस्य लोकाद् उत्क्रान्तस्य मुक्तस्य क्रमप्राप्यत्वावगमाच्च एते अन्नमयादय आत्मानः पञ्चचेतना अन्नाद्यनुमिति पञ्चभूताधिष्ठारः कारणभूताः पुरुषा ब्रह्मविष्णुरुद्रेश्वर सदाशिवसंज्ञाः। चलेगा कौन है? विचारयिष्यामः। किसमें? नमो पदार्थाय भूतानां विस्फिदानस्य ओनोस्त्वा सदत् Solamente solipad, de volar. Facebook